प्यारे भक्तों, आज बुधवार का दिन भगवान गणेश जी को समर्पित है। आज के दिन गजानन महाराज की पूजा अर्चना व गजानन महाराज के मंत्रों का जाप या श्रवण विशेष लाभदायक होता है, क्योंकि भगवान गणेश जी बुद्धि, समृद्धि और धन, यश, वैभव को प्रदान करने वाले देवता है। साथ ही भगवान गणेश जी को विघ्नहर्ता भी कहा गया है। प्रिय भक्तों, आपका बड़े से बड़ा दुख भी गजानन महाराज पल भर में दूर कर देते हैं। तो अगर आप धन की कमी से परेशान हैं, बढ़ते कर्ज से परेशान हैं, बीमारी से परेशान हैं, शादी विवाह में आ रही अड़चनों से परेशान है, धंधा व्यापार ना चलने से परेशान है, तो प्यारे भक्तों, आज से ही भगवान गणेश जी के इस चमत्कारी दिव्य मंत्र का प्रतिदिन 108 बार जाप या श्रवण प्रारंभ कर देना। सभी समस्याएं पलक झपकते ही दूर हो जाएंगी। प्रिय भक्तों, गणेश जी का यह मंत्र इतना शक्तिशाली है कि अगर आप इसे सच्चे मन से पूरे विश्वास के साथ पूरा 108 बार सुन भी लेंगे तो आपको वही लाभ प्राप्त होगा जो जाप करने से प्राप्त होता है। यानी इस मंत्र के श्रवण मात्र से ही आपके सभी कष्ट छूमंतर हो जाएंगे। प्यारे भक्तों, आइए गजानन महाराज के इस दिव्य मंत्र को सच्चे मन से कम 108 बार सुन लेते हैं। लेकिन उससे पहले सभी भक्तों से एक छोटा सा निवेदन है कि अगर वीडियो पसंद आए तो वीडियो को दिल से एक लाइक अवश्य करें और आगे भी इसी तरह के वीडियो देखने के लिए हमारे चैनल ओम मंत्र को सब्सक्राइब करके कमेंट में ओम गणेशाय नमः लिखना बिल्कुल ना भूले। तो प्रिय भक्तों, मंत्र है वेदांत वेदम जगतामधीशं देवादिबन्धं सुकृतिकगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये। विनायकं तं शरणं प्रपद्ये। वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतिकगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये। विनायकं तं शरणं प्रपद्ये। वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतिकगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये। विनायकं तं शरणं प्रपद्ये। वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतिकगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये। विनायकं तं शरणं प्रपद्ये। वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतिकगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये। विनायकं तं शरणं प्रपद्ये। वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतिकगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये। विनायकं तं शरणं प्रपद्ये। वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतिकगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये। विनायकं तं शरणं प्रपद्ये।
वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतेक्यगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवाधिवन्दं सुकृतेक्यगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतेक्यगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतेक्यगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतेक्यगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतेक्यगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवाधिवन्दं सुकृतेक्यगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतेक्यगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतेक्यगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतेक्यगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतेक्यगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवाधिवन्दं सुकृतेक्यगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं
शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतेकगम्यं स्तम्भे रमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतेकगम्यं स्तम्भे रमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतेकगम्यं स्तम्भे रमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतेकगम्यं स्तम्भे रमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतेकगम्यं स्तम्भे रमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतेकगम्यं स्तम्भे रमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतेकगम्यं स्तम्भे रमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतेकगम्यं स्तम्भे रमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतेकगम्यं स्तम्भे रमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतेकगम्यं स्तम्भे रमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतेकगम्यं स्तम्भे रमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतेकगम्यं स्तम्भे रमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये
विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिवन्द्यं सुकृतिकगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिवन्द्यं सुकृतिकगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिवन्द्यं सुकृतिकगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिवन्द्यं सुकृतिकगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिवन्द्यं सुकृतिकगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिवन्द्यं सुकृतिकगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिवन्द्यं सुकृतिकगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिवन्द्यं सुकृतिकगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिवन्द्यं सुकृतिकगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिवन्द्यं सुकृतिकगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिवन्द्यं सुकृतिकगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिवन्द्यं सुकृतिकगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं विनायकं तं
शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवाधिवन्दं सुकृतेकगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिवन्दं सुकृतेकगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिवन्दं सुकृतेकगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिवन्दं सुकृतेकगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिवन्दं सुकृतेकगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवाधिवन्दं सुकृतेकगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिवन्दं सुकृतेकगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिवन्दं सुकृतेकगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिवन्दं सुकृतेकगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिवन्दं सुकृतेकगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवाधिवन्दं सुकृतेकगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिवन्दं सुकृतेकगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं
विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतिकगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतिकगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतिकगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतिकगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतिकगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतिकगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतिकगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतिकगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतिकगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतिकगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतिकगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतिकगम्यं स्तम्भेरमास्यं
नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतिक्यगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवाधिवन्दं सुकृतिक्यगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतिक्यगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतिक्यगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतिक्यगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतिक्यगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवाधिवन्दं सुकृतिक्यगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतिक्यगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतिक्यगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतिक्यगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतिक्यगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवाधिवन्दं सुकृतिक्यगम्यं
स्तम्भे रमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतेकगम्यं स्तम्भे रमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतेकगम्यं स्तम्भे रमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतेकगम्यं स्तम्भे रमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतेकगम्यं स्तम्भे रमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतेकगम्यं स्तम्भे रमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतेकगम्यं स्तम्भे रमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतेकगम्यं स्तम्भे रमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतेकगम्यं स्तम्भे रमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतेकगम्यं स्तम्भे रमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतेकगम्यं स्तम्भे रमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतेकगम्यं स्तम्भे रमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिबन्धं
सुकृतिक्यगम्यम् स्तम्भे रमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतिक्यगम्यं स्तम्भे रमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतिक्यगम्यं स्तम्भे रमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतिक्यगम्यं स्तम्भे रमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतिक्यगम्यं स्तम्भे रमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतिक्यगम्यं स्तम्भे रमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतिक्यगम्यं स्तम्भे रमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतिक्यगम्यं स्तम्भे रमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतिक्यगम्यं स्तम्भे रमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतिक्यगम्यं स्तम्भे रमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतिक्यगम्यं स्तम्भे रमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतिक्यगम्यं स्तम्भे रमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं
देवादिबन्धं सुकृतिक्यगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवाधिवन्दं सुकृतिक्यगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतिक्यगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतिक्यगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतिक्यगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये वेदान्तवेदं जगतामधीशं देवादिबन्धं सुकृतिक्यगम्यं स्तम्भेरमास्यं नवचन्द्रचूडं विनायकं तं शरणं प्रपद्ये विनायकं तं शरणं प्रपद्ये